ॐ आगावो अग्मन्नुत भद्रमक्रन् सीदन्तु गोष्ठे रणयन्त्वस्मे प्रजापतिः पुरुरूपा इह स्युः इन्द्राय पूर्वीरुषसो दुहानाः इन्द्रो यज्वने प्रणते च शिक्षति उपेद्ददाति न स्वं मुषायति भूयो भूयो रगिमिदस्य वर्धयन् अभिन्ने खिल्ले निदधाति देवयुम् न तानशन्ति न दभाति तस्करः नैना अमित्रो व्यथिरादधर्षति देवागिश्च याभिर्यजते ददाति च ज्योगित्ताभिः सचते गोपर्वारेणुककाटो अश्नुते न सग्स्कृतत्रमुपयन्ति ता अभि उरुगायमभजन्तस्य ता अनु गावो मर्त्यस्य विचरन्ति यज्वनः गावो भगो गाव इन्द्रो मे अच्छात् गावः सोमस्य प्रथमस्य भक्षः इमाया गावः स जनास इन्द्रः इच्छामि धृदा मनसा चिदिन्द्रम् यूयं गावो मे दगथा कृशञ्चित् अश्लीला बृहद्वो वयमुच्यते सभासु प्रजावतीः सूयवसगं ऋषन्तीः शुद्धा अपप्रपाणे पिबन्तीः मावस्तेन ईशतमाघशगुंसः परिबोहेति रुद्रस्य वृञ्ज्यात् उपेदमुपपर्चनम् आसु गोषूपपृच्यताम् उपऋषभस्य रेतसि उपेन्द्र तव वीर्ये। ॐ शान्तिः शान्तिः शान्तिः।